अथ पञ्चमोऽध्यायः विनियोगः। ओम अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपा महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे विनियोगः। ध्यान ओम घंटाशूलहला निशंख मुसले चक्रम धनु सायकम् हस्ताब्जेर्दधतिं घनान्त विलस शीतांशुतुल्य प्रभा गौरी देह समुद्भवां त्रिजगत आधारभूतां महा पूर्वामत्र सरस्वती मनुवजे शुंभादिदेत्यार्दिने। ओम क्लीम ऋषिरुवाच पुरा शुंभ निशुंभाभ्याम असुराभ्याम शचीपते त्रैलोक्यं यज्ञभागाश्च ऋता मदबलाश्रयात् तावेव सूर्यतां तद्वदिधिकारं तथेन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्दिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्यः पराजितः ऋताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृतः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सो स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदः। इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवः देवा ऊचुः नमो दिव्ये महादेव्यै शिवायै सततं नमः नमः प्रकृत्ये भद्रायै नियतः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्ये सुखायै सततं नमः कल्याणे प्रणतामृद्यै सिद्धे कुर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्म्यै सर्वाण्यै तै नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यैकृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यैकृत्यै नमो नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यैकृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्येत्यभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या, भूतेषु सततं तस्यै व्याप्तिदिव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत्, नमस्तस्यै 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 नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत्, नमस्तस्यै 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 नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत्, नमस्तस्यै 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 नमो नमः। सुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता, करोतु सानः शुभहेतुरीश्वरी, शुभानि भद्राण्यविहन्तु चापदः। या साम्प्रतं चोद्यतदेत्यतापितेरस्माभिरीशा च सुरेर्नमश्यते, या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच, एवं स्तवादियुक्तानां देवानां तत्र पार्वती, स्नातुमभ्याययुतो ये जह्नव्यान्नृपनन्दनः, साब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिः स्तूयतेऽत्र का, शरीरकोशतश्चास्यः समुद्भूता प्रवीक्षिवान्। स्तोत्रं ममैतत्क्रियते शम्भुदैत्य निराकृतिः, देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यतस्यः पार्वत्या निःसृताम्बिका, कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गता यान्तो कृष्णा भूत्सापि पार्वती, कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपां विप्राणां सुमनोहरां, ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा, काप्यास्ते स्त्रीमहाराज भाषयन्ती हिमाचलम्। नैव तात्र क्वचिद्रूपं दृष्टं केनचिदुत्तमं, ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर। श्रीरत्नमदिचार्वङ्गी
द्योतयन्ति दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवाहयः विमानं हंस संयुक्तम् एतत्तिष्ठति तेङ्गणे रत्नभूतमिहानीतं यदासीत् वेदशोद्भुतं निधिरे स महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददो चाब्धिर्मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथा यं सञ्जनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया ऋता पाशः शलिलराजस्य भ्रातुस्तव परिगृहे निशुम्भस्याब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददो तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यारितानि ते श्रीरत्नमेषां कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वच शुम्भः स तदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं दिव्यमहासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलो देशेति शोभने सा देवितां ततप्राह स्वक्षणं मधुरया गिरा दूत उवाच देवी दैत्येश्वर शुम्भ श्रीलोके परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताग्न्यसर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः स यदाह शृणुस्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगः यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमदनोद्भूतम् अश्वरत्नं ममामरेः उच्चैः श्रवसंज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयां सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भ मुरुविक्रमम् भज त्वं चञ्चलापाङ्गी रत्नभूतासि वेय्यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिगृहात् एतद्बुद्ध्या समालोच्य मत्परिगृहतां व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् दिव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातां मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे
यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासिमैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठे दग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनः श्री त्वमेकिका इन्द्राद्यः सकला देवा स्तस्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां श्रीप्रयाश्चसि सम्मुखं सा त्वं गच्छ मय्येवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि। दिव्युवाच एवमेतद्बले शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत्। ॐ ॐ जय जय श्रीमार्खण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये पञ्चमः ॐ तत्स सत्या सन्तु मम सकलिष्टकां सिद्ध्यर्थं श्रीजगदम्बार्पणमस्तु। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये दिव्या दूतसंवादो नाम पञ्चमोऽध्यायः श्रीजगदम्बार्पणमस्तु।